पावमानीरध्येति ऋषिभिः संभृतं रसं सर्वं सपूतमश्नाति स्वरितं मातरिश्वना स्वाहा। ॐ पावमानीर्योध्येति ऋषिभिः संभृतं रसं तस्मै सरस्वती दुहे क्षीरं सर्पिर्मधोदकम्। ॐ पावमानीः स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संभृतो रसो ब्राह्मणेष्वमृतं हितम्। ॐ पावमानी दधन्तु न इमं लोकमधोऽमं कामान् समर्थयन्तु नो देवी देवैः समाहृताः। ॐ येन देवाः पवित्रेणात्मानं पुनते सदा तेन सहस्रधारेण पावमानीः पुनन्तु नः। ॐ पावमानीः स्वस्त्ययनीः ताभिर्गच्छति नादनं पुण्याश भक्षान् भक्षयति अमृतत्वं च गच्छति।